माता सपिता सपितराः विश्वे देवा आदित्यः पंचजना आदित्यजातमदित्यजनितवम् यो वो शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिर्मोक्षदया शान्तिः विदेवा शान्तिः शान्तिर्ब्रह्म शान्तिः सर्वगुण शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यथा समीयते ततो नो अवयं कुरु सन्ना कुरु प्रजाभ्यो वयन्ना पशुभ्यः विश्वानि देव सवितुरितानि परासुवार्धवरं धन्नः सुवाकराणान्त्वा गणपतिगुं हवामहे प्रियाणान्त्वा प्रियपतिगुं हवामहे निधीनान्त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्वधमत्वमजाति गर्वधम्